श्रीगणेशाय नमः। अथ श्री महागौरी स्तोत्रम्। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम्, अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। कवचम् ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां, नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम्, ईश्वरार्धशरीरिणीम्, अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं। जन्ममृत्युजरातीतां जन्ममृत्युजरापहां, क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां। ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां, प्रधानपुरुषातीतां सावित्रीं वेदमातरं। ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां, विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां। विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं, सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं। पाहि मां देवदेवेशि शरणागतवत्सले, नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते। त्वं माता मम कल्याणी, पिता सर्वेश्वरः शिवः। सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये। विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः, ततः परं प्रजाः सर्वा मैथुनप्रभवः किल। संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं, शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते। नैव सृष्टं त्वया पूर्वं
शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां
परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्याङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवाः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां
सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहं कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ अथ ब्रह्माकृतं गौरी स्तोत्रम् ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्यः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि
सन्ततिस्तस्य वर्धते। श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। कवचम् ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्तां, ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां, मूलप्रकृतिमीश्वरीं। जन्ममृत्युजरातीतां जन्ममृत्युजरापहां, क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां। ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां, प्रधानपुरुषातीतां सावित्रीं वेदमातरं। ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां, विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां। विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं, सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं। पाहि मां देवदेवेशि शरणागतवत्सले, नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते। त्वं माता मम कल्याणी, पिता सर्वेश्वरः शिवः। सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये। विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः। ततः परं प्रजाः सर्वा मैथुनप्रभवः किल। संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं। शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते। नैव सृष्टं त्वया पूर्वं
शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां
परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्याङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां
सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ अथ ब्रह्माकृतं गौरी स्तोत्रम् ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति हि नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि
सन्ततिस्तस्य वर्धते। श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। कवचम् ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम्, अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं, जन्ममृत्युजरातीतां जन्ममृत्युजरापहां, क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां, ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां, प्रधानपुरुषातीतां सावित्रीं वेदमातरं, ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां, विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां, विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं, सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं, पाहि मां देवदेवेशि शरणागतवत्सले, नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते। त्वं माता मम कल्याणी, पिता सर्वेश्वरः शिवः, सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये, विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः, ततः परं प्रजाः सर्वा मैथुनप्रभवः किल। संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं, शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते। नैव सृष्टं त्वया पूर्वं
शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति हि नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां
परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्याङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां
सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ अथ ब्रह्माकृतं गौरी स्तोत्रम् ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि
सन्ततिस्तस्य वर्धते। श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां। सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां। वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं। कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी। ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं। डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। कवचम् ओङ्कारः पातु शीर्षे मां। ह्रीं बीजं मां हृदये। क्लीं बीजं सदा पातु नभो गृहो च पादयोः। ललाटकर्णौ हूं बीजं पातु महागौरी मां। नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम्। अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं। जन्ममृत्युजरातीतां जन्ममृत्युजरापहां। क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां। ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां। प्रधानपुरुषातीतां सावित्रीं वेदमातरं। ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां। विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां। विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं। सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं। पाहि मां देवदेवेशि शरणागतवत्सले। नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते। त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः। सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये। विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः। ततः परं प्रजाः सर्वा मैथुनप्रभवः किल। संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं। शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते।
नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरीं भजेम पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् कवचम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णौ हूं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ। अथ ब्रह्माकृतं गौरी स्तोत्रम्। ब्रह्मोवाच त्वां नमामि शिवां शान्ताम् ईश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीं जन्ममृत्युजरातीतां जन्ममृत्युजरापहां
क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमिताम् अष्टमूर्त्यङ्गिनीमजां प्रधानपुरुषातीतां सावित्रीं वेदमातरं ऋग्यजुः सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमायाप्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्ट्यर्थं शङ्करप्रिये विविधाश्च प्रजाः सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजाः सर्वा मैथुनप्रभवः किल संवदयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वया पूर्वं शक्तीनां यत्कुलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थम् अंशेनैकेन शाश्वते मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्मणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्यात् ससर्जात्मसमप्रभाम् आहतां प्रहसन् प्रेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यथेप्सितम् आदाय शिरसा शम्भुः आज्ञां सा परमेश्वरी अभवद्दक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराद्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति नः श्रुतिः ततः प्रभृति विप्रेन्द्रा मैथुनप्रभवाः प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते श्रीमहागौरी देव्यार्पणमस्तु।